ते तु राज्ञो वचः श्रुत्वा व्यथिता विनताननाः नागच्छेम ऋषेर्भीता अनुनेष्यन्ति तं नृपम् वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश्च तान् क्षमान् आनेष्यामो वयं विप्रं न च दोषो भविष्यति एवमङ्गाधिपेनैव गणिकाभिर्ऋषेः सुतः आनीतोर्वर्षयद्देवः शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता पुत्रांस्तव विधास्यति सनत्कुमारकथितमेतावद् व्याहृतं मया अथ हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत यथसृष्यशृङ्गस्तवानीतो येनोपायेन सोच्यत्याम् हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे नवमः सर्गः सम्पूर्णम्।